सुप्रभातं सर्वेषां। गतवर्गे वयं समस्याः पुनः दशमपाठस्य अन्वयक्रमं दृष्टवन्तः। अद्य षष्ठपाठतः दशमपाठपर्यन्तं समस्याः याः सन्ति तान् तथा सुभाषितानि इति एतान् अंशान् अद्य पठामः। आदौ मङ्गलं कुर्मः। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। ब्रवीमि संस्कृतं वाचा, ध्यायामि संस्कृतं हृदा, कुर्वे सेवाञ्च कायेन वन्दे संस्कृतमातरम्। यो नरः संस्कृतव्योम्नि ह्यालयं रमते मुदा, संस्कृतिं चैव संस्कारं विन्दते नात्र संशयः। हार्दं स्वागतं सर्वेषाम्। आदौ शब्दरूपाणि पश्यामः। तत्र राजन् शब्दः पुनः शरत् शब्दम् आदौ पश्यामः। वेङ्कटरमण महोदय। नमस्कार भगिनी। राम राम। राम राम राम, नमस्ते। नकारान्तः पुल्लिङ्गः राजन् शब्दः। नकारान्तः पुल्लिङ्गः राजन् शब्दः। राजा राजानौ राजानः। राजा राजानौ राजानः। हे राजन् हे राजानौ हे राजानः। हे राजन् हे राजानौ हे राजानः। राजानं राजानौ राज्ञः। राजानं राजानौ राज्ञः। राज्ञा राजभ्यां राजभिः। राज्ञा राजभ्यां राज्ञभिः। राज्ञे राजभ्यां राजभ्यः। राज्ञे राजभ्यां राजभिः। राजभ्यः। राजभ्यः। राज्ञः राजभ्यां राजभ्यः। राज्ञां राजभ्यां राज्ञभ्यः। राज्ञः राज्ञोः राज्ञाम्। राज्ञः राज्ञोः राज्ञाम्। राज्ञि राजनी राज्ञोः राजसु। राज्ञी राजनी राज्ञौ राज्ञेषु। धन्यवादः महोदय। धन्यवादः भगिनि। तत्र राजभिः राजभ्यः राजभ्यः राज्ञां राजसु इति भवेत्। अग्रे श्रीनिवास महोदय। आं महोदय। दकारान्तस्त्रीलिङ्गः शरद् शब्दः। दकारान्तः स्त्रीलिङ्गः शरत् शब्दः। शरत् शरदौ शरदः। शरत् शरदौ शरदः। हे शरत् हे शरदौ हे शरदः। हे शरत् हे शरदौ हे शरदः। शरदं शरदौ शरदः। शरदं शरदौ शरदः। शरदा शरद्भ्यां शरद्भिः। शरदा शरद्भ्यां शरद्भिः। शरदे शरद्भ्यां शरद्भ्यः। शरदे शरद्भ्यां शरद्भ्यः। शरदः शरद्भ्यां शरद्भ्यः। शरदः शरद्भ्यां शरद्भ्यः। शरदः शरदोः शरदाम्। शरदः शरदोः शरदाम्। शरदि शरदोः शरत्सु। शरदि शरदोः शरत्सु। धन्यवादः महोदय। धन्यवादः। एवं सम्पत् इति शब्दः अपि भवति। सम्पत् सम्पदौ सम्पदः इत्येवम् आपत् मृद् इत्यादि शब्दाः अपि एवमेव भवन्ति। तादृशान् अन्यान् शब्दान् अपि
एवम् अभ्यासं कर्तुं शक्नुमः। अग्रे समस्याः, तत्र 5 समस्याः वयं ज्ञातवन्तः। कथं समस्या भवति? कदाचित् भिन्नवाक्ययोजनेन अथवा अपरवाक्यस्य योजनेन प्रथमस्य वाक्यस्य समाधानं प्राप्नुमः। एवमेव सन्धिविच्छेदकरणेन अथवा अक्षराणाम् इतस्ततः कृत्वा पठनेन अथवा किं कुत्रचित् समासः अथवा सन्धिः अस्ति चेत् तस्य योजनेन अथवा भिन्न अर्थकल्पनेन समस्यां वयं परिहर्तुं शक्नुमः इति पूर्वं 5 वयं ज्ञातवन्तः। अद्य अन्यां समस्यां पश्यामः। किमस्ति? हुताशनश्चन्दनपङ्कशीतलः इति समस्या। अत्र हुताशनः नाम अग्निः इत्यर्थः। अग्निः किं भवति? अग्निः उष्णः खलु? चन्दनपङ्कशीतलः, चन्दनं यत् सैण्डल् इति वदामः, चन्दनचूर्णम् इति स्वीकर्तुं शक्नुमः। चन्दनशीतलः, चन्दनं शीतलं भवति। तर्हि अत्र समस्या का अस्ति? अग्निः चन्दनवत् शीतलः भवति इति समस्या अस्ति। कथं भवितुम् अर्हति? अग्निः तु उष्णः, चन्दनं शीतलम्। एतत् उष्णं शीतलं परस्परं विरुद्धमस्ति। अतः अग्निः कथं शीतलः भवितुं शक्नोति इति समस्या अस्ति। तदर्थं कविः एवं समाधानं करोति। किमिति? सुतं पतन्तं समवेक्ष्य पावके न बोधयामास पतिं पतिव्रता तदा भवत्तत्पतिभक्तिगौरवात् हुताशनश्चन्दनपङ्कशीतलः इति। अत्र किम् अस्ति इत्युक्ते, पावके सुतं पतन्तं समवेक्ष्य, गृहे पतिपत्नी एवं लघुशिशुः अस्ति। तत्र पावकः अग्निः, पावके सुतं पतन्तं समवेक्ष्य, अग्नौ इतोपि कश्चन कालः भवति चेत् पुत्रः किं भवति? अग्नौ पतति अथवा अग्निं प्रविशति इति तत्र एवं शिशुः गच्छन् अस्ति। तत् समवेक्ष्य, तद् दृष्ट्वा पतिव्रता पतिं न बोधयामास इति अस्ति। अत्र किम् अस्ति इत्युक्ते, पतिः विश्रान्तिं स्वीकुर्वन् अस्ति। कुत्र? पत्न्याः अङ्के, आन् हर् लैप्। पतिः किं कुर्वन् अस्ति? ही इस् टेकिङ्ग् रेस्ट् आन् हिस् वैफ्स् लैप्। अतः पतिव्रता पतिं न बोधयामास। अतः पत्नी किं करोति? सः पत्युः निद्राभङ्गं न करोति। तदा किं भवति? तदा भवत् तत् पतिभक्तिगौरवात्। अग्निदेवः अपि एतस्याः पत्न्याः पतिव्रताधर्मं सः ज्ञास्यति। यदि सा उत्तिष्ठति तदा पत्युः निद्राभङ्गः भवति इति ज्ञात्वा सा किमपि न करोति, पतिं न उत्थापयति। अतः तत् पतिभक्तिगौरवात्, तस्याः पतिभक्तिगौरवं दृष्ट्वा अग्निदेवः किं भवति? हुताशनः अग्निदेवः चन्दनपङ्कशीतलः, स्वयं शीतलः भवति इति अस्याः समस्यायाः समाधानं कविना एवं दत्तम्। एकवारं सम्पूर्णमत्र कथं कृतम् इति पश्यामः। पावके पतन्तं सुतं समवेक्ष्य पतिव्रता पतिं न बोधयामास तदा तत् पतिभक्तिगौरवात् हुताशनः चन्दनपङ्कशीतलः अभवत् इति
समस्यायाः हुताशनश्चन्दनपङ्कशीतलः इति समस्यायाः समाधानं दत्तम्। अग्रे वार्धके यौवने वापि केसरी भात् विशिष्यते इति। अत्र किं केसरी भात् इति खाद्यविशेषस्य योजनं कृतमस्ति खलु इति कदाचित् शङ्का अथवा एतादृशपदं संस्कृते अपि अस्ति वा इति किं सन्देहः भवति। केसरी भात् इट् इस् अ स्वीट् which is made with rice or suji rava. With that अत्र किम् अस्ति इत्युक्ते वार्धके सामान्य अर्थः कथं भवितुमर्हति वार्धके यौवने केसरी भात् किञ्चित् विशिष्टं भवति। वार्धके इत्युक्ते वृद्धाप्ये यौवने युवावस्थायाम् एतेषु अवस्थासु केसरी भात् खाद्यविशेषः सर्वेषाम् इष्टं भवति इति सामान्यार्थः अस्ति। अत्र इदानीं कुत्र समस्या अस्माभिः परिहरणीया इति चेत् केसरी भात् इत्यत्र इति खाद्यविशेषे अस्माकं समस्यायाः समाधानम् अस्ति। कथम् इति चेत् अत्र केसरी भात् इति अस्ति। अत्र किमपि कर्तुं शक्नुमः वा? आम् शक्नुमः। केसरी इभात् इति विभागं कुर्मः चेत् केसरी ईकारः इभात् इभः इत्युक्ते गजः इति अर्थः। तर्हि केसरी भात् इत्यत्र सवर्णदीर्घसन्धिः अस्ति। अतः तस्य विभागं कुर्मः चेत् केसरी इत्युक्ते सिंहः इभः गजः। तर्हि किं भवति केसरी सिंहः वार्धके यौवने च इभात् विशिष्यते इभात् गजात् विशिष्यते इति वयं प्राप्नुमः। अत्र किमर्थं सिंहः वार्धके पुनः यौवने विशिष्यते गजात् विशिष्यते इति चेत् एकं वयं जानीमः सिंहः वनराजा अस्ति। सः प्राणिनां राजा अस्ति। पुनः सः युद्धकौशलं जानाति। अनुक्षणं कथं ततः जयं प्राप्तव्यम् अथवा समस्या आयाति चेत् कथं ततः मुक्तिं प्राप्तव्यम् इति सः जानाति। पुनः गात्रविशेषेणापि गजः स्थूलः अस्ति। गात्रविशेषेणापि सिंहः गजात् विशिष्यते। सिंहः शीघ्रं धावति, गजः शीघ्रं धावितुं न शक्नोति। अतः किम् अत्र समस्यायाः समाधानं वार्धके यौवने च केसरी इभात् विशिष्यते इति समस्यायाः समाधानम्। अत्र 4 प्रश्नाः सन्ति। अस्यां समस्यायां ये प्रश्नाः पृष्टाः तेषु एव उत्तरम् अपि अस्ति। आदौ श्लोकं पश्यामः। किं नरः कुरुते गानं कं कं पुष्णाति जाङ्गलं कामितार्थप्रदा देवगवी किं शुकवत्वनम् इति अत्र समस्या अस्ति। किमस्ति 4 प्रश्नाः अस्यां समस्यायां सन्ति। आदौ सामान्यार्थं पश्यामः। किमस्ति? किं नरः कुरुते गानं, कः नरः गानं कुरुते गायति इति प्रश्नः। कं कं पुष्णाति जाङ्गलं, जाङ्गलं नाम मांसम् इति अर्थः। मांसं कं कं पोषयति, पुष्णाति पोषयति इति अर्थः। कामितार्थप्रदा, अत्र अवग्रहचिह्नं द्रष्टुं शक्नुवन्ति। का अमितार्थप्रदा देवगवी, का देवगवी अमितार्थप्रदा, इष्टार्थं
करोति इति। किं शुकवत् वनं, शुकवत् वनं शुकाः पैरेट्स्, यत्र हरिद्वर्ण किं शुकवत् वनं यत्र शुकाः सन्ति तादृशं वनं किम् अस्ति इति प्रश्नः। अस्य प्रश्नेषु एव उत्तरम् अस्ति इति आदौ उक्तं। तर्हि किं करणीयं? पदस्य योजनं करणीयं वा अथवा भिन्नार्थः कल्पनीयः वा इति ज्ञातव्यं। तत्र आदौ प्रथमस्य प्रश्नस्य समाधानं पश्यामः। किं नरः इति अस्ति। अत्र यदि अवलोकयन्ति चेत् किं नरः इति भिन्नं भिन्नम् अस्ति। किं नरः इति पदद्वयम् अत्र द्रष्टुं शक्नुमः। यदि योजयित्वा लिखामः, इफ् वी combine those words, then किन्नरः इति भवति। तत्र अनुस्वारः किं भवति? नकारः भवति। किन्नरः, किन्नरः कश्चन देवविशेषः। सः स्वर्गलोके गानं करोति, स्वर्गलोके गीतं गायति सः। अतः किम् उत्तरं किं प्राप्तं? किं नरः कुरुते गानम् इत्यस्य प्रश्नस्य उत्तरं किन्नरः इति उत्तरं। कः गानं कुरुते? किन्नरः गानं कुरुते। तर्हि द्वितीयः प्रश्नः कः अस्ति? कं कं पुष्णाति जाङ्गलं, जाङ्गलं कं कं पुष्णाति। अत्र कं कम् इति अस्ति खलु, अत्र किं भवति? द्वितीया विभक्तिः अस्ति वस्तुतः। कं कम् इति द्वितीया विभक्तिः अस्ति, परन्तु इफ् वी रैट् टुगेदर् योजयामः चेत् कं कं कम् इति भवति। अत्र कवर्गः अस्ति इति कारणतः अनुस्वारस्य ङकारः पञ्चमवर्णः भवति, कङ्कम् इति भवति। कङ्कं, कङ्कः पक्षिविशेषः, सः गृध्रः, गृध्रस्य जातौ कश्चन पक्षिविशेषः अस्ति। तर्हि किं भवति? जाङ्गलं कङ्कं पुष्णाति इति उत्तरं भवति। जाङ्गलं कङ्कं पुष्णाति। तर्हि तृतीयः प्रश्नः कः आसीत्? का अमितार्थप्रदा देवगवी इति प्रश्नः। अत्र पूर्वं किम् उक्तं? सवर्णदीर्घसन्धिः अस्ति इति उक्तं। का अमितार्थप्रदा इति। यदि वयं सवर्णदीर्घसन्धिं निस्सारयामः तर्हि किं भवति? कामितार्थप्रदा इति प्राप्नुमः। कामितार्थप्रदा इत्युक्ते अस्माकं या कामना अस्ति, या इच्छा अस्ति, ताम् इच्छां पूरयति। तादृशी काचित् गौः अस्ति, सा का? सा कामधेनुः। तर्हि उत्तरं किं? कामितार्थप्रदा देवगवी का कामधेनुः इति। अन्तिमः प्रश्नः, किं शुकवत् वनम् इति अस्ति। किं शुकवत् वनं? शुकाः, पैरेट्, तस्य वर्णः कः? हरिद्वर्णः। किं शुकवत् वनम्। अत्र किं शुकवत् इति योजनीयं। किं शुकवत् इति यत् पदद्वयम् आसीत्, किं शुकवद् वनम् इति योजयामः चेत् किं शुकवृक्षः, मुत्तुग इत्यपि उच्यते, अथवा पलाशः इत्यपि कथयन्ति। सः वृक्षः सर्वदा हरिद्वर्णेन भवति, इट् इस् आल्वेस् इन् ग्रीन्। अतः किं शुकवत्, तत्र वर्णविशेषेण किं शुकवत् इति प्रश्नः आसीत्। अतः उत्तरं किं? किं शुकवृक्षः, किं शुकवृक्षयुक्तं वनं, किं वनम् इति अर्थः। एवं अस्यां समस्यायां क्वचित् पदद्वयोः मेलनेन, क्वचित् सन्धिविच्छेदः यत्र आसीत् तत् निवारणेन एवं समस्यायाः समाधानं दत्तम् अस्ति। शतचन्द्रं नभस्थलम् इति प्रश्नः। शतचन्द्रम् इत्युक्ते शतं
चन्द्राः सन्ति कुत्र नभस्थलम् आकाशे तथा दृष्टं वा अस्माभिः नैव दृष्टं शतं चन्द्राः वयम् आकाशे न दृष्टवन्तः तर्हि कथम् एतत् सम्भवति इति प्रश्नः अस्ति आकाशः शतं चन्द्रैः युक्तः इति समस्या अस्ति तर्हि समाधानं किम् इति चेत् दामोदरकराघातविह्वलीकृतचेतसा दृष्टं चाणूरमल्लेन शतचन्द्रं नभस्थलम् इति समस्यायाः समाधानम् उक्तम् अत्र किमासीत् कश्चन प्रसङ्गः अस्ति सन्निवेशः अस्ति कृष्णं जानीमः वयं कृष्णः मथुरां गत्वा चाणूर इत्यादिभिः सह मल्लयुद्धं करोति सः सन्दर्भः अत्र स्वीकृतः अस्ति दामोदरः श्रीकृष्णः दामोदर कराघात कर आघात अत्र मुष्टिप्रहारः इति स्वीकर्तुं शक्नुमः विह्वलीकृतचेतसा तस्य मनः किं जातं विह्वलीकृतम् इत्युक्ते मुष्टिप्रहारेण सः शक्तिहीनः जातः उत्थातुं न शक्तवान् इति दृष्टं चाणूरमल्लेन चाणूरः इति मल्लः सः किं दृष्टवान् शतचन्द्रं नभस्थलं तस्याः प्रहारेण श्रीकृष्णस्य कराघात मुष्टिप्रहारेण सः आकाशे इत्युक्ते तस्य शिरः एवं भ्रमणं जातम् अतः तेन सः किं दृष्टवान् आकाशे शतचन्द्रं सः दृष्टवान् इति समस्यायाः शतचन्द्रं नभस्थलम् इति समस्यायाः समाधानम् एवं दत्तम् अन्तिमा समस्या पानीयं पातुमिच्छामि त्वत्तः कमललोचने यदि दास्यसि नेच्छामि नो दास्यसि पिबाम्यहम् अत्र किं श्लोके किम् उक्तम् इति चेत् हे कमललोचने अहं त्वत्तः भवत्याः सकाशात् अथवा भवत्याः हस्तात् पानीयं पातुमिच्छामि पानीयं पानयोग्यं किमपि फलरसः वा चायं वा अथवा यत्किमपि पानीयम् अस्ति तत् अहं पातुमिच्छामि इति वदति द्वितीयवाक्ये किं वदति यदि दास्यसि नेच्छामि यदि त्वं दास्यसि यदि ददासि तर्हि अहं नेच्छामि अहं न स्वीकरोमि अथवा न पिबामि नो दास्यसि पिबाम्यहम् यदि न दास्यसि यदि त्वं न दास्यसि तर्हि अहं पिबामि किम् अत्र कथं विरुद्धं वदति खलु इति चेत् तत्र समस्यायाः समाधानम् अत्र दास्यसि इति पदे अस्ति दास्यसि इति अत्र सामान्यतः किम् अस्ति दाधातोः भविष्यत्कालरूपम् अस्ति दास्यसि इति मध्यमपुरुषरूपं दास्यसि इति अत्र अस्माभिः किं करणीयं सन्धिविच्छेदः करणीयः दास्यसि किमस्ति यकारः दृश्यते वी कैन सी यकार इज आदेश ऑफ यकार यकारः कदा आदेशः भवति इन यण् सन्धि इकारस्य स्थाने अकार इकारयोः यदा पूर्वपरवर्णयोः इकारस्य स्थाने यकार य इति आदेशः भवति तर्हि किं भवति दासी असि दासी असि इति तर्हि इदानीं वाक्यं पश्यामः वा अत्र दासी असि इत्यत्र स्थलद्वये दासी असि इति अस्ति तर्हि कथं भवति यदि त्वं दासी असि तर्हि न इच्छामि तर्हि पानीयं न इच्छामि यदि त्वं दासी
न असि तर्हि अहं पिबामि इति सः वदति। यदि दासी अस्ति चेत् अहं त्वत्तः भवत्याः सकाशात् पानीयं न इच्छामि। यदि दासी त्वं न असि, यदि दासी नास्ति तर्हि अहं पिबामि, पानीयं पिबामि इति एवं सन्धिविच्छेदेन समस्यायाः समाधानं वयं प्राप्नुमः। विशिष्यते इत्यनेन किञ्चित् विशेषयुक्तम् इति भवति। देवगवी यत्र देवाः अपि तां धेनुमपि पूजयन्ति, अतः देवगवी। आम्, तत्र वस्तुतः कामितार्थप्रदा इत्यत्र का अमितार्थप्रदा इति वयं विभागं कुर्मः चेत् सवर्णदीर्घसन्धिः भवति। सो तत्र अवग्रहचिह्नम् अस्ति। कथं तत्र इति चेत् पूर्वम् एव सूचितं, कदाचित् वयं पुस्तकेषु अपि द्रष्टुं शक्नुमः। वेरेवर् द पूर्वरूपा सवर्णदीर्घसन्धि comes, then they will write avagraha chinha. But now we are using the avagraha chinha only for purva rupa sandhi. Before that they used for savarna dirgha sandhi also they use that avagraha chihnam. So here ka amitartha prada was the question in ka amitartha prada devagavi. But when we get the answer, we have to combine those words. So we have to do savarna dirgha sandhi, kamitartha prada iti sandhim तथा भिन्नार्थः अस्माभिः कल्पनीयः भवति। अस्तु, अग्रे सुभाषितानि। तत्र पूर्वं we get to know that we have practiced, we have memorized the subhashitas. अद्य तेषां किम् अन्वयार्थं पुनः पदविभागं तात्पर्यं च वयं पश्यामः। तत्र we have in each lesson we have 2 subhashitas. So क्रमेण एकैकं पश्यामः। प्रथमपाठतः पश्यामः। आशाया ये दासास्ते दासा सर्वलोकस्य आशा येषां दासी तेषां दासायते लोकः इति सुभाषितम् अस्ति। अस्य पदविभागम् अमृतारां भगिनी करोति वा? नमस्ते भगिनी। नमस्ते। आशायाः ये दाशाः ते दाशाः सर्वलोकस्य आशा येषां दासी तेषां दाशायते लोकः। सम्यक्। एवमेव अन्वयं कर्तुं प्रयत्नं करोति वा? क्रियापदं किमस्ति? दासायते। सम्यक्, दासायते। दास्यते। अत्र कर्तृपदं किं भवति? ये ये लोकः। लोकः शक्यते। लोकः। अस्तु, वयमेव पश्यामः कथं भवति इति। धन्यवादः। धन्यवादः। अत्र किमस्ति? आदौ श्लोके कुत्र सन्धिः अस्ति इति पश्यामः। दासास्ते इति अस्ति। सो यत्र विसर्गः भवति, wherever the visarga comes, sometimes it may replace with sakara or shakara or repa, or sometimes it will deleted, it will become lopa. So evam tatra vibhagaः सन्ति विसर्गसन्धेः। अत्र किमस्ति? दासाः ते इति इत्यत्र सकारः आगतः अस्ति। Even here also dasaha sarvalokasya. Here also in the place of visarga sakara has come as adesha. So
आशायाः ये दासाः ते दासाः सर्वलोकस्य। आशा येषां दासी तेषां दासायते लोकः इति पदविभागः। अत्र अन्वयार्थः, अन्वयक्रमेण एव अन्वयार्थः अपि अस्ति। किम् अस्ति? ये जनाः आशायाः इच्छायाः दासाः भवन्ति। दासाः इत्युक्ते स्लेव्स् इति, दासाः भवन्ति। ते सर्वलोकस्य दासाः। ते किं भवन्ति? सर्वलोकस्य दासाः भवन्ति। यथा लोकः आशा वदति तथा ते कार्यं कुर्वन्ति। आशा येषां दासी, परन्तु आशा एव येषां अन्यस्य आशा यदि दासी अस्ति, सर्वेण्ट् सेवकः अस्ति, तर्हि तेषां दासायते लोकः। तेषां तादृशजनानां लोकः, प्रपञ्चः किं भवति? दासायते, दासरूपेण भवति इति अत्र अन्वयार्थः एवं दत्तः। तर्हि आहत्य तात्पर्यं किम् इति चेत्, ये जनाः तत्र आशा कीदृशी अस्ति? आशायाः अन्त्यं न भवति। इदानीं अहम् इदानीं शालां गच्छामि अथवा परीक्षा अस्ति मम। किं भवति? मम उत्तमाः अङ्काः प्राप्तव्याः इति आशा अस्ति। यदि उत्तम अङ्कं प्राप्नोमि तर्हि अन्यत् किमपि करणीयं, ततः अन्यत् किमपि भवति। अथवा बालः अस्ति, सः फलम् इच्छति। द बाय् वाण्ट्स् फ्रूट् आर् चाक्लेट्। यदि तद् दद्मः, न इतोपि अन्यदपेक्षते, इतोपि अन्यदपेक्षते। एवम् आशा किं भवति? निरन्तरम् एकस्य अनन्तरम् एका उत्पन्ना भवति आशा। अतः यदि वयम् आशायाः दासाः भवामः, इफ् यु बिकम् द सर्वेण्ट् आफ् आशा, तर्हि किं भवति? सर्वलोकस्यापि तत्र नियन्त्रणं न भवति। एकस्य अनन्तरम् एकम् अपेक्षते, अपेक्षाः अधिकाः भवन्ति। येषां दासी, आशा येषां दासी, या आशा जनैः अथवा जनैः आशायाः नियन्त्रणं यदि क्रियते, तर्हि सा आशा तस्य जनस्य सेविका भवति। तदानीं ते स्वयं नियन्त्रणं कर्तुं शक्नुवन्ति। इदानीं फलं दृष्ट्वा फलं खादामि इति इच्छा न भवति। यदि बुभुक्षा अथवा तस्य अपेक्षा अस्ति तर्हि एव खादन्ति, अन्यथा न खादन्ति। अतः किम् उक्तमत्र? ये आशायाः दासाः भवन्ति ते सर्वलोकस्यापि दासाः एव भवन्ति। यत्किमपि प्राप्तव्यं चेदपि तत्र आशा उत्पन्ना भवति, अतः तत् कार्यं कुर्वन्ति। परन्तु विशिष्टानां जनानां, येषाम् आशा एव दासी अस्ति, ते तु प्रपञ्चं सर्वमपि स्वनियन्त्रणे स्थापयितुं शक्नुवन्ति इति सुभाषितस्य अर्थः। एवं द्वितीयं सुभाषितं पश्यामः। साधूनां दर्शनं पुण्यं तीर्थभूता हि साधवः, तीर्थं फलति कालेन सद्यः साधु समागमः। श्रीलता भगिनी पदविभागं करोतु। साधूनां दर्शनं पुण्यं तीर्थभूता हि साधवः, तीर्थं फलति कालेन सद्यः साधु समागमः। सम्यक्। अन्वयं कर्तुं प्रयत्नं करोति वा? किं क्रियापदं किम् अस्ति? व्हाट् इस् द वर्ब हियर? दर्शनं नो, फलति, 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 फलति। सम्यक्। सो किं फलति अथवा केन
किमपि साधूनां दर्शनं पुण्यं फलति हा साधवः कीदृशाः साधवः इस् प्लूरल् हा कीदृशाः दट् इस् द करेक्ट् सा ओके कीदृशः तीर्थभूता तीर्थभूताः साधवः साधवः तत्र दृष्टान्तरूपेण सम् एक्साम्पल् दे हाव् गिवन् कथं साधूनां दर्शनं भवति इति अत्र सामान्यार्थः धन्यवादः भगिनी सामान्यार्थः किमस्ति तीर्थस्य पुनः साधूनां दर्शनं तत्र कथम् इति उक्तमस्ति पश्यामः कथम् इति साधूनां दर्शनं पुण्यं दर्शनं पुण्यं साधवः पुण्यं प्राप्नुमः साधूनां दर्शनेन साधवः विशिष्टव्यक्तयः इति दर्शनेन आफ्टर् सीयिंग देम we get some punya good thing किमर्थं साधवः कीदृशाः इति चेत् साधवः तीर्थभूताः they are तीर्थम् इत्युक्ते तीर्थक्षेत्रं तीर्थं किं करोति पुण्यं ददाति अतः ते तीर्थभूताः सन्ति तीर्थं कालेन फलति किमस्ति तीर्थं तत्र तीर्थक्षेत्रदर्शनेन पुण्यं कालेन फलति अनुक्षणं we do not get the fruit after seeing the तीर्थक्षेत्र but we will get the fruit later अतः तीर्थं कालेन फलति परन्तु साधुसमागमः सद्यः फलति साधुसमागमः साधूनां दर्शनेन किं भवति पुण्यं शीघ्रं वयं प्राप्नुमः सद्यः इन्स्टन्ट्लि एवम् अत्र साधूनां गुणः कीदृश तेषां दर्शनेन पुण्यं प्राप्नुमः तच्च पुण्यं शीघ्रमेव फलं ददाति इति उक्तमस्ति अत्र आङ्ग्लार्थमपि वयं ज्ञातुं शक्नुमः किमस्ति तीर्थयात्रां कुर्मः सर्वे अपि वयं वृद्धाप्येव अथवा यदा समयः भवति तीर्थक्षेत्रदर्शनं कुर्मः तेन पुण्यं प्राप्यते इति तु वयं जानीमः परन्तु एतदपेक्षया तीर्थक्षेत्रदर्शनं तीर्थक्षेत्रं गत्वा तत्र देवस्य दर्शनस्य अपेक्षया साधूनां दर्शनेन साधूनां सज्जनानाम् अथवा विशिष्टव्यक्तीनां दर्शनेन अत्र विशिष्टव्यक्तयः इत्युक्ते केवलं धनिकाः अथवा किमपि एकं पोजिशन् मध्ये सन्ति तादृशाः इति न ते साधूनां व्यक्तित्वं ते सर्वदा न प्रपञ्चयन्ति दे विल् नाट् से ऐ एम् लैक् दिस् ऐ एम् लैक् दिस् तेषां सर्वदा गूढरूपेण एव भवन्ति तादृशः साधवः सन्ति तेषां दर्शनेन पुण्यं शीघ्रं प्राप्तुं वयं शक्नुमः इति इदं सुभाषितं सूचयति साधूनां दर्शनस्य महत्त्वं सूचयति कदाचित् कस्यचित् साधोः दर्शनेन अस्माकं पुण्यप्राप्त्या सह पापम् अपि नश्यति अतः कदाचित् अस्माकं जन्मनः मुक्तिः अपि प्राप्येत अतः तादृशाः साधवः भवन्ति अग्रिमम् अंगं गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डं वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चत्याशापिण्डम् अत्र किम् आदौ पदविभागं पश्यामः पार्वती भगिनी नमस्ते महोदय नमस्ते अंगं गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डं वृद्धः याति
गृहीत्वा दण्डं तदपि न मुञ्चति आशा पिण्डम्। धन्यवादः। धन्यवादः। अत्र आदौ शब्दान् वयं पश्यामः। यत्र अत्र मुञ्चति आशापिण्डं, मुञ्चत्याशापिण्डं, यण् सन्धिः। पूर्वम् अस्माभिः ज्ञातं यत्र विसर्गः भवति श्लोकेषु ओकारः अथवा एकारः अथवा केवलं वृद्ध इति एतादृश सन्दर्भाः भवन्ति चेत् पदविभागसन्दर्भे वृद्धः इति विसर्गसहितम् अस्माभिः विसर्गसहितः पदविभागः अस्माभिः करणीयः। तर्हि अत्र किम् अस्ति इति किम् उच्यते अन्वयं पश्यामः आदौ। अङ्गम्, अङ्गम् इत्युक्ते शरीरस्य अवयवः, अङ्गम् अवयवं। गलितं किमस्ति? शक्तिहीनं जातम् अस्ति। मुण्डं पलितं, मुण्डं शिरः, तत्र पलितम् इत्युक्ते केशाः, केशाः श्वेतवर्णीयाः जाताः। श्वेत अथवा ग्रे इति अत्र उक्तमस्ति। कृष्णवर्णस्य अपेक्षया तेषामपि आयुः क्षीणः इति अर्थः। तुण्डं दशनविहीनं जातं, तुण्डं मुखं, दशनविहीनं, दशनं केन क्रियते? वित् अवर् teeth we use some cut or like that the process happens. दशन विहीनं, दन्तविहीनम् इति अर्थः अत्र। दन्तविहीनं जातं, मुखं दन्तविहीनं जातं। वृद्धः, वृद्धः एवं एतादृश सर्वान् अंशान् वयं वृद्धे एव, वृद्धाप्ये वयं द्रष्टुं शक्नुमः। किं भवति? शक्तिः न भवति, केशाः श्वेतवर्णीयाः भवन्ति, एवमेव दन्ताः न भवन्ति। तथापि वृद्धः किं करोति? दण्डं गृहीत्वा गच्छति, याति, गच्छति। किमर्थं? तदपि आशापिण्डं न मुञ्चति। एवं वृद्धाप्ये एते अंशाः न सन्ति चेदपि वृद्धस्य आशापिण्डम्, आशा इति या अस्ति, इच्छा, सा न मुञ्चति, सा वृद्धं त्यक्त्वा न गच्छति। अतः आशायुक्तः वृद्धः दण्डं गृहीत्वा याति इति अस्मिन् सुभाषिते किम् आशा, पूर्वं प्रथमसुभाषिते किं दृष्टवन्तः? आशा दासी, आशायाः ये दासाः भवन्ति इति उक्तं खलु, तेषां यत्र आशा भवति तादृशानां जनानां सा आशा एवं वृद्धाप्ये अपि तान् न त्यजति इति एवमपि अत्र सूचितमस्ति। किम् आदौ अत्र तु वृद्धाप्यस्य लक्षणानि उक्तानि। एवं देहः क्षीणः भवति, केशाः कदाचित् न भवन्ति अथवा कदाचित् तेऽपि पलिताः भवन्ति। पुनः दन्ताः न भवन्ति, किमपि खादनीयं चेत् दन्ताः न भवन्ति। एतादृशसन्दर्भेऽपि अस्माकं किं वृद्धस्य, अत्र वृद्धस्य उदाहरणं स्वीकृतं, वृद्धः दण्डं गृहीत्वा गच्छति। किमर्थं? तस्य आशाः याः भवन्ति ताः दुर्बलाः न जाताः, ताः इतोपि सुदृढाः सन्ति आशाः। अतः आशायुक्तः सः दण्डं गृहीत्वा गच्छति। अतः किम् अस्ति, किम् उक्तम्? आशापिण्डं न मुञ्चति। एवं एतादृश निःशक्तियुत देहे अपि, शक्तिरहित देहे अपि आशा सर्वदा स्वस्य स्थानं दृढं संस्थाप्य तान् तादृश वृद्धाप्य, तादृश वयसि अपि तान् न जहाति। लौकिकसुखम् एव सर्वे कामयमानाः भवन्ति
इति अत्र उक्तमस्ति। अतः आशायाः दासाः न भवामः। अग्रिमं धनानि जीवितं चैव परार्थे प्राज्ञ उत्सृजेत् सन्निमित्ते वरं त्यागो विनाशे नियते सति। एना भगिनी पदविभागं करोतु। राम राम राम। एना भगिनी, कैन यू हियर मी? अस्तु, अनन्तरम् अवकाशं कल्पयामि। भास्कर महोदय, नमस्ते भगिनी। नमस्ते। पदविभागं करोतु। धनानि जीवितं च एव परार्धे प्राज्ञः उत्सृजेत् सन्निमित्ते वरं त्यागः विनाशे नियते सति। धन्यवादः। अत्र धन्यवादः। किं सन्धिः कुत्रापि अस्ति वा? परार्धे, परा प्लस अर्धे परार्धे, अन्यत्र? चैव, च प्लस एव चैव। सम्यक्, उत्तमं महोदय। थैंक यू। एवं पदविभागः अस्ति। पदविभागं वयं ज्ञातवन्तः। धनानि जीवितं च एव परार्थे प्राज्ञः उत्सृजेत् सन्निमित्ते वरं त्यागः विनाशे नियते सति इति अस्ति। तत्र किम् अस्ति? अस्मिन् सुभाषिते आदौ अन्वयं पश्यामः। प्राज्ञः, प्राज्ञः पण्डितः, प्राज्ञः अथवा उत्तम सद्गुणवान् तादृशः धनानि जीवितं च परार्थे उत्सृजेत्। किं करोति? गुणवान् किं करोति? धनानि, धनं यदस्ति, जीवितं, धनानि जीवितं, जीवितं नाम हिस् लैफ्, परार्थे उत्सृजेत्, परार्थं, फॉर द सेक ऑफ अदर्स, परोपकारार्थम् इति स्वीकर्तुं शक्नुमः। परार्थे, अन्यस्य कृते, परार्थे, उत्सृजेत्, त्यजति, त्यजेत् इति। विनाशे नियते सति, विनाशः आपत् अथवा संकष्टम् इति यदुच्यते, यदा आपत् सन्निहितम् अस्ति चेत् त्यागः वरं, त्यागः सैक्रिफाइस इज बेटर इति उच्यमानमस्ति। तात्पर्यं पश्यामः। किम् अस्ति? अत्र सज्जनस्य अथवा बुद्धिमान् यः अस्ति तस्य लक्षणम् अथवा सः किं करोति इति अस्मिन् सुभाषिते उक्तम्। किं करोति? इतरेषाम्, अन्येषाम् उपकाराय अथवा तेषां हितं भवतु इति दृष्ट्या बुद्धिमान् किं करोति अथवा प्राज्ञः किं करोति? धनं पुनः स्वस्य जीवनं सः त्यक्तुं सिद्धः स्यात्। किमर्थम् इति चेत्, त्यागः तु वयं किम् इति जानीमः, सद्गुणेषु त्यागः अपि एकः गुणः अस्ति। किमर्थं तेन जीवितं पुनः धनानि त्यक्तव्यानि इति चेत्, यदि विनाशः समीपे अस्ति चेत् अथवा केनचित् अस्माभिः त्यक्तव्यं भवति, तादृशसन्दर्भः अस्ति चेत् तदानीं त्यागः एव बहु मुख्यः भवति। त्यागः करणीयमेव इति त्यागस्य अत्र कदा करणीय, पुनः कीदृशाः त्यागं कुर्वन्ति, परोपकारार्थम् एवं त्यागं कुर्वन्ति इति अत्र बुद्धिमतः पुनः त्यागस्य च विशेषता अत्र सूचिता। अग्रे श्लोकार्धेन प्रवक्ष्यामि यदुक्तं ग्रन्थकोटिभिः परोपकारः पुण्याय पापाय परपीडनम् इति। अत्र किं पदविभागं पश्यामः।
सुब्रह्मण्यन महोदय नमस्ते भगिनी। नमस्ते। पदविभागः श्लोक अर्धेन प्रवक्ष्यामि यत् उक्तं ग्रन्थकोटिभिः पर उपकारः पुण्याय पापाय परपीडनम्। सम्यक्, धन्यवादः महोदय। धन्यवादः। अत्र पदविभागसन्दर्भेऽपि इदम् अस्माभिः अवलोकनीयं। यत्र सन्धियुक्तं भवति, इदानीं सन्धिविभजनं कुर्मः चेत् तत्र द्वितीयान्तं वा प्रथमान्तं वा something should be there. अत्र इदानीं सन्धिः अस्ति श्लोकार्थेन इति, श्लोकेन अर्धेन श्लोकार्धेन इति भवति। अतः विभागसन्दर्भे श्लोकार्धेन इत्येव विभागं कुर्मः। श्लोकार्धेन प्रवक्ष्यामि यत् उक्तं ग्रन्थकोटिभिः परोपकारः, अत्रापि सन्धिः अस्ति पर उपकारः इति, परन्तु परोपकारः इति एकमेव पदं स्वीकुर्मः। पुण्याय पापाय परपीडनम् इति। अत्र परोपकारविषये अस्मिन् श्लोके उक्तमस्ति। किं ग्रन्थकोटिभिः यत् उक्तं तत् इति अध्याहारः, तत् श्लोकार्धेन प्रवक्ष्यामि। किं तत्? परोपकारः पुण्याय, परपीडनं पापाय भवति। भवति इति अध्याहारं कर्तुं शक्नुमः। किं ग्रन्थकोटिभिः इति चेत् बहुषु ग्रन्थेषु अथवा बहुषु किं साहित्येषु अथवा श्लोकेषु एतादृशेषु यत् उक्तं, something has been said. किं तत् इति चेत् तद् यदुक्तं तद् अहम् अर्धेन श्लोकेन, अत्र यदि द्वितीया पङ्क्तिः अस्ति सः अर्धः, श्लोकस्य अर्धभागः, श्लोकार्धेन अहं वदामि। तर्हि किम् उक्तं? ग्रन्थकोटिभिः किम् उक्तम् इति चेत् परोपकारः पुण्याय, परोपकारः अन्येषां सहायकरणं, परोपकारः पुण्याय भवति, पुण्यं कल्पयति, पुण्यं प्राप्नुमः, परोपकारकरणेन पुण्यं प्राप्नुमः। परपीडनं पापाय, परपीडनम् अन्येषां पीडादानम् अथवा कष्टेन कष्टदानम् एतादृशं पापाय भवति इति उक्तमस्ति। तर्हि किम् अर्थं पश्यामः। अत्र किं सदा अन्येषां सज्जनाः किं कुर्वन्ति? अन्येषाम् उपकारमेव कुर्वन्ति। इतरेषां किम् उत्तमकर्मकरणेन अथवा सहायकरणेन अस्माकं पुण्यं वर्धते। यदि पीडा दीयते, पीडा क्रियते, तर्हि तेन पापम् अधिकं भवति अथवा दुष्परिणामाः अधिकाः भवन्ति इति ग्रन्थकोटिभिः बहुषु ग्रन्थेषु इदम् उक्तं, तत् अहं श्लोकार्धेन उक्तवान् इति। एवम् अत्र किं परोपकारः सामान्यगुणः, हेल्पिंग अदर्स is very we need that in our daily routine. यदि वयम् अन्येषां सहायं कुर्मः, अन्यः अस्मान् करोति, अतः परोपकारः करणीयः, सः पुण्याय भवति इति अत्र बहु श्लोकार्धेन उक्तम् अस्ति। जलबिन्दुनिपातेन क्रमशः पूर्यते घटः, स हेतुः सर्वविद्यानां धर्मस्य च धनस्य च। अन्तिमं सुभाषितम् अद्य पदविभागः। जलबिन्दुनिपातेन क्रमशः पूर्यते घटः, सः हेतुः, स हेतुः इति अस्ति, सः हेतुः सर्वविद्यानां धर्मस्य च धनस्य च। अन्वयार्थः
जलबिन्दुनिपातेन क्रमशः घटः पूर्यते. जलबिन्दुनिपातेन एकैक जलस्य बिन्दुः पतति चेत् तेन क्रमशः घटः पाट् किं भवति पूरितं भवति. इट् विल् बि फिल्ड्. सर्वविद्यानां धर्मस्य धनस्य च सः हेतुः. सर्वविद्यानां विद्या नाम ज्ञानम् इति अत्र स्वीकर्तुं शक्नुमः. ज्ञानं धर्मस्य धनस्य च हेतुः भवति, कारणं भवति. कथम् इति चेत् अत्र सद्गुणः अथवा ज्ञानं सम्पत् धनम् इत्युक्ते सम्पत्. अत्र एतान् सर्वान् अपि युगपत् अथवा एकवारमेव वयं प्राप्तुं न शक्नुमः. कथं प्राप्तव्यं तर्हि इति चेत् जलबिन्दु उदाहरणं किं दृष्टान्तः कः? जलबिन्दुनिपातेन घटः कथं पूर्यते? क्रमशः पूर्यते. अतः यथा जलबिन्दुनिपातेन घटः पूर्यते तथा मन्दं मन्दं स्टेप् बै स्टेप् वी हेव् टु अर्न् अथवा वी हेव् टु गेट् आल् दीस् थिङ्ग्स्. what are the things? विद्या, धर्मः, धनं. धर्मः कथं क्रमशः प्राप्तुं शक्यते? यदि धर्मे एवं करोतु एवं न करोतु इति अस्ति चेत् व्यवहारे एकैकम् इदानीं दोषः कृतः अस्ति चेत् तस्य परिहारः करणीयः. सो in that way we can get knowledge and dharma and sampat, wealth. So by step by step we can grow slowly इति अत्र उक्तम् अस्ति. ततः पूर्वं अनौन्स्मेण्ट् किञ्चित् अस्ति. किम् इत्युक्ते वयं इदं ज्ञातवन्तः. किं? संक्षेपरामायणम् अन्वयक्रमे वयं दृष्टवन्तः. तत्र किम् इतोपि if you want to learn more then you can enroll for this course. It will start from January 27th. Classes will be on Monday and Wednesday. Timings 7:30 to 8:30. तत्र इतोपि अधिकं ज्ञातुं शक्नुमः. अपि च so we have Wednesday and Friday we have classes usually, but next week instead of Friday we will have class on Tuesday. So that is 31st December and 1st January. We will have class on these 2 days. So timings will be same. That's why we have cancelled the class on Friday. So please attend on Tuesday. तत्र अद्य किं किं पठितम् अस्माभिः इति चेत् अन्वयक्रमः क्षम्यतां समस्यायाः 5 समस्याः ज्ञाताः. एवमेव त्रयाणां पाठानां सुभाषितानि अस्माभिः ज्ञातानि. प्रश्नाः सन्ति वा? केचन प्रश्नाः तदानीमेव उक्ताः. अनुवादपद्धतिम् अपि पठामः, क्रमेण पठामः. दासायते इदम् अग्रिम वर्गे वक्ष्यामि. दासायते लकारः कः, धातुः कः इति प्रश्नः अस्ति. अग्रिमवर्गे सूचयामि. So the next class will be on Tuesday. Tuesday and next week classes will be on Tuesday and Wednesday. So we don't have class on Friday. Timings will be same. अन्ये प्रश्नाः न सन्ति. तर्हि समापयामः इति चिन्तयामि. धन्यवादाः. अभ्यासं कुर्वन्तु. यद्यत् पठितमस्ति ज्ञायते इत्यस्य जानाति इत्यस्य किम् अनियर् प्रत्ययः किमस्ति? ज्ञातव्यं ज्ञानीयम् इति भवति.
पातव्यं पानीयं ज्ञातव्यं ज्ञानीयम् इति भवति अस्तु तर्हि सो नेक्स्ट क्लास विल बी ऑन ट्यूसडे एंड वेडनेसडे धन्यवादाः राम राम राम